अहोबिले गारुडशैलमध्ये कृपावशात् कल्पितसन्निधानं लक्ष्म्या समालिङ्गितवामभागं लक्ष्मीं नृसिंहं शरणं प्रपद्ये। सभायै नमः। एकादश दिवसीय तर्कसंग्रह न्यायबोधिन्याः कार्यशालायाः चतुर्थदिने वयं स्मः। अस्मिन् दिने अस्मान् अनुगृह्णातुं समागताः सन्ति नवीनमहाभागाः। तेभ्यः स्वागतीकर्तुम् अहं कलाशालापक्षतः अनुरुन्धे अस्माकं न्यायविभागीय अध्यापकाः अस्माकं गुरुवर्याः लक्ष्मीन्द्रसिंह महाचार्याः सम्प्रार्थ्यन्ते। एकादश दिवसीय राष्ट्रीय न्याय तर्कसंग्रह न्यायबोधिनी ग्रन्थस्य कार्यशाला सम्प्रति अस्यां कलाशालायाम् आयोज्यमाना वर्तते। तत्र प्रथमदिनत्रयं तावत् सी.के. नरसिंहन् महोदयाः निरूपितवन्तः न्यायबोधिन्यां। सम्प्रति अस्माकं कलाशालायाः भूतपूर्वछात्रः सम्प्रति चन्द्रशेखरेन्द्र सरस्वती विश्वमहाविद्यालये विभाग अध्यक्षत्वेन कार्यं करोति नवीन महोदयः। तस्य कृते सर्वेषां पक्षतः अहं स्वागत वचांसि वच्मि। आचार्याः धन्यवादाः। नवीनमहाभागाः सम्प्रार्थ्यन्ते, तेषां सौकर्यानुगुणं पाठयन्तु इति। दृश्यते वा? दृश्यते वा? श्रूयते? नवीन महाभागाः ध्वनिः श्रूयते वा भवतां? श्रूयते वा? इदानीं श्रूयते, सम्यक् स्पष्टं श्रूयते। तर्हि समीपे स्थापनीयं भवतः। ॐ गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। एकत्वादिव्यवहारहेतुसंख्या सा नवद्रव्यवृत्तिः एकत्वादिपरार्थपर्यन्ता एकत्वं नित्यमनित्यञ्च नित्यगतं नित्यम् अनित्यगतं द्वित्वादिकं तु सर्वत्र अनित्यमेव इति उच्यते। इति तर्कसंग्रहवाक्यम्। एतत् प्रायः पूर्वम् अध्यापकैः पाठितं स्यात्। अतीतादिव्यवहारहेतुकालः प्राच्यादिव्यवहारहेतुर्दिक् इति सन्दर्भे यादृशप्रक्रिया आसीत् सा एव प्रक्रिया अत्रापि अस्माभिः चिन्तनीयमस्ति। नाम तथापि पुनरेकवारम् अहं कथयामि। व्यवहारः नाम ज्ञानजनकशब्दः, ज्ञानजनकशब्दप्रयोगः व्यवहारः इति उच्यते। नाम श्रोतुः यथा ज्ञानं स्यात् तदनुगुणः यः शब्दप्रयोगः स एव व्यवहारः इति उच्यते अस्माभिः। इदानीं
अयम् एकः इमौ द्वौ एते त्रयः इति एवं व्यवहाराः शब्दप्रयोगाः अस्माभिः क्रियन्ते। सः शब्दप्रयोगः कथं भवति, किं निबन्धनः सः शब्दप्रयोगः इति चेत् अर्थं बुद्ध्वा शब्दरचना इति न्यायः वर्तते। आदौ कश्चन अर्थः भवेत्, घटः इति कश्चन अर्थः अस्ति चेदेव तम् अर्थम् अस्माभिः प्रतिसन्धाय अयं घटः इति एवं शब्दप्रयोगः अस्माभिः क्रियते। तथा च अर्थः आदौ भवेत्, ततः परम् अस्माकम् अर्थज्ञानं भवेत्, तन्निबन्धनः भवति शब्दप्रयोगः अयं घटः अयं पटः इति एवं शब्दप्रयोगः भवति। तथैव अत्रापि संख्या इति कश्चन पदार्थः अस्ति चेदेव एकत्वं संख्या, द्वित्वं संख्या, त्रित्वं संख्या इति कश्चन पदार्थः अस्ति चेदेव तम् अर्थम् अस्माभिः प्रतिसन्धाय ततः परम् अयम् एकः इमौ द्वौ इमे त्रयः इति अस्माभिः शब्दाः प्रयुज्यन्ते अथवा शब्दप्रयोगाः अस्माभिः क्रियन्ते। तथा च एकत्वादिव्यवहारः, एकत्वादिज्ञानजनकः यः शब्दप्रयोगः अयम् एकः इमौ द्वौ इमे त्रयः इति ये व्यवहाराः सन्ति तद् हेतुभूतः पदार्थः कः इत्युक्तौ संख्या इति अत्र प्रतिपाद्यते। तथा च संख्यायाः लक्षणम् एकत्वादिव्यवहारहेतुत्वम् इति। इयं संख्या नाम गुणः। गुणः इत्युक्तौ कुत्र भविष्यति इति चेत् द्रव्ये एव। तदपि कस्मिन् द्रव्ये इति शङ्कायाम् उक्तं। संख्या तावत् नवद्रव्येषु, पृथिव्यादिषु नवसु द्रव्येषु इयं संख्या भवति इति कृत्वा सा नवद्रव्यवृत्तिः इति उक्तम्। अस्तु, संख्या नाम कति संख्या, एकत्वं, द्वित्वं, त्रित्वं, चतुष्त्वम् इति रीत्या कियत्पर्यन्तमस्ति संख्या इति चेत् एकत्वादिः, एकत्वम् आदिः यस्याः संख्यायाः सा संख्या एकत्वादिः। एवं परार्धं पर्यन्तं यस्याः संख्यायाः सा परार्धपर्यन्ता इति एवं विग्रहः अत्र। तथा च एकत्वादिः संख्या पुनः परार्धपर्यन्ता इति अत्र एकत्वादि परार्धपर्यन्ता इति उक्तम्। तत्रापि एकत्वं संख्या या वर्तते सा क्वचित् नित्या भवति, क्वचित् अनित्या भवति। कुत्र नित्या भवति सा एकत्वसंख्या इत्युक्तौ नित्येषु द्रव्येषु या संख्या भवति सा नित्या संख्या, एकत्वसंख्या। नित्येषु इदानीं काले एकत्वसंख्या अस्ति, सा एकत्वसंख्या नित्या भवति। कुतः? नित्यगतत्वात्। घटेषु अपि एकत्वसंख्या वर्तते, सा संख्या तावत् अनित्या भवति। किमर्थम् इत्युक्तौ घटस्य अनित्यत्वात् तद्घटसंख्यायाः अपि अनित्यत्वम्। परन्तु द्वित्वादिकं नित्येपि अस्तु नाम अनित्येपि अस्तु नाम सा द्वित्वादिसंख्या सर्वथा अनित्या एव। कुतः इत्युक्तौ तत्र उच्यते द्वित्वादिसंख्या तावत् आश्रयबुद्धिजन्या भवति। आश्रयबुद्धिजन्यत्वात् कार्यत्वात् सा संख्या अनित्या एव इति अत्र तर्कसङ्ग्रहवाक्यार्थः। एवमेव अग्रिमं लक्षणमस्ति परिमाणम्। मानव्यवहार असाधारणं कारणं परिमाणम्। मानम् इत्युक्तौ परिमाणमेव। परिमाणं व्यवहारं प्रति असाधारणं कारणं यदस्ति तत् परिमाणम् इति उच्यते। उदाहरणं पूर्वोक्तरीत्या एव चिन्तनं कर्तव्यं। परिमाणम् अयं ह्रस्वः, दीर्घः, पुनः अयम् अणुः, अयं महान्
इति ह्रस्वत्वं दीर्घत्वम् अणुत्वं महत्त्वं परिमाणं भवति। एतादृश परिमाणम् इति कश्चन पदार्थः लोके अस्ति इत्यतः एव अयं ह्रस्वः, अयं दीर्घः, अयम् अणुः, अयं महान् इति एवं व्यवहारः भवति इति कृत्वा, एवं शब्दप्रयोगः भवति इति कृत्वा मानव्यवहारः, मानज्ञानजनकः यः शब्दप्रयोगः, तादृशशब्दप्रयोगं प्रति असाधारणं कारणं भवति परिमाणम् इति अत्र लक्षणार्थः। एतदपि परिमाणं नवसु द्रव्येषु वर्तते। यदा उक्तमेव पूर्वं परमाणु पृथिव्याम् अथवा परमाणुध्वनिके विद्यमानं यत् परिमाणमस्ति तत् किमस्ति, अणुपरिमाणमेव। तत्र द्रव्ये अणुरूपपृथिव्यां विद्यमानं यत् परिमाणमस्ति तत् अणुपरिमाणमेव। पुनः तृणकादौ पृथिव्यां विद्यमानं परिमाणमेतस्ति तत्र महत्त्वं परिमाणम् अस्ति। पुनः आकाशे काले दिशि आत्मनि च विद्यमानं परिमाणं परममहत्त्वपरिमाणम् इति उच्यते। आहत्य किम् आगतम् इत्युक्तौ सर्वेषु द्रव्येषु परिमाणं तु वर्तते, अतः तत् नवद्रव्यवृत्ति इति उक्तम्। तच्च परिमाणं कतिविधम् इति चेत् चतुर्विधम्। अत्र तर्कसङ्ग्रहपाठे अणु महत् दीर्घं ह्रस्वञ्च इति यद्यपि उक्तमस्ति, अस्माभिः एवं पठनीयमस्ति, अणुत्वं परिमाणं, महत्त्वं परिमाणं, दीर्घत्वं परिमाणं, ह्रस्वत्वं परिमाणम् इति पठनीयम्। किमर्थमित्युक्तौ तत्र भावप्रधाननिर्देशः इति उच्यते। इत्युक्तौ तद् अणौ विद्यमानः यः भावः अणुत्वं तत्तात्पर्यकः अयं शब्दप्रयोगः अणु इति। वस्तुतः अणु इति उक्तं चेदपि अणुत्वं परिमाणम् इति अस्माभिः चिन्तनीयम् इति। तथा च मानव्यवहार असाधारणं कारणं परिमाणं नवद्रव्यवृत्ति तच्चतुर्विधम् अणु महत् दीर्घं ह्रस्वञ्चेति इति। अत्रापि न्यायबोधिनी अंशः नास्ति, यतः पूर्वव्याख्यातमेव इदम् इति कृत्वा तत्र न्यायबोधिनी नास्ति। अग्रे इत्थमेव इतोपि पृथग्व्यवहारहेतुः, संयुक्तव्यवहारहेतुः, परापरव्यवहारहेतुः इति एते अंशाः भविष्यन्ति, पठामः। पृथग्व्यवहार असाधारणं कारणं पृथक्त्वम् इति अस्ति। पृथग्व्यवहारः नाम कीदृशव्यवहारः इति चेत् घटः पटात् पृथक्, पटः घटात् पृथक्, वाहनं गृहात् पृथक्, गृहं वाहनात् पृथक् इति एवं पृथग्व्यवहारः, पृथक्त्वविषयकज्ञानजनकः यः शब्दप्रयोगः व्यवहारः विद्यते, तादृशव्यवहारं प्रति असाधारणं कारणं भवति पृथक्त्वम्। यदि पृथक्त्वम् इति कश्चन पदार्थः लोके नास्ति चेत् पृथग्व्यवहारः न भवति। अतः पृथग्व्यवहारं प्रति असाधारणं कारणं भवति पृथक्त्वम्। तच्च पृथक्त्वं सर्वेषु द्रव्येषु भवति। कुतः चिन्तयितुं शक्यते अस्माभिः। पृथिवी जलात् पृथक्, पुनः जलं पृथिवीतः पृथक्, जलम् अथवा जलात् तेजः पृथक्, तेजसः वायुः पृथक् इति एवं रीत्या अस्माभिः चिन्त्यते चेत् नवसु द्रव्येषु पृथक्त्वमिति कश्चन गुणः भवत्येव। तथा च पृथग्व्यवहार असाधारणं कारणं पृथक्त्वं सर्वद्रव्यवृत्ति इति जातम्। इतः परं संयोगः अयमपि कश्चन पदार्थः गुणविशेषः वर्तते। संयुक्तव्यवहारहेतुः संयोगः इति कश्चन पदार्थः अस्ति इत्यतः एव इमौ संयुक्तौ घटपटौ संयुक्तौ इति एवं संयुक्तव्यवहारः भवति। तथा च संयुक्तव्यवहारं प्रति
असाधारणं कारणं भवति संयोगः इति। अयमपि संयोगः सर्वद्रव्यवृत्ति, सर्वेषु द्रव्येषु संयोगः अवश्यं भवत्येव। तथा च संख्या, परिमाणं, पृथक्त्वं, संयोगः, विभागः इति इमे पञ्चगुणाः अपि सर्वेषु द्रव्येषु वर्तन्ते। अतः इमे गुणाः सर्वद्रव्यसाधारणगुणाः इति अस्माभिः उच्यते। इतः परम् अग्रिमः गुणः वर्तते विभागः। अत्र किञ्चित् सावधानम् अस्माभिः चिन्तनीयम्। संयोगनाशकः गुणः विभागः इति उच्यते। काचित् प्रक्रिया उच्यते अस्माभिः। प्रथमतः क्रिया, क्रियया जायते विभागः, विभागात् जायते पूर्वदेशसंयोगनाशः, ततः उत्तरसंयोगः, ततः क्रियानाशः इति कश्चन क्रमः विद्यते। तत्र अन्ये अंशाः त्यज्यन्ताम्। तत्र क्रिया, क्रियातः विभागः, विभागात् पूर्वदेशसंयोगनाशः इति एतावद् अंशं चिन्तयन्तु इदानीं। तत्र क्रियया जायते विभागः। विभागः किं करोति इत्युक्तौ पूर्वं यः संयोगः आसीत् तत् संयोगं नाशयति अयं विभागः। तथा च संयोगनाशकः गुणः भवति विभागः इति अत्र लक्षणार्थः। अत्र दलद्वयमस्ति। संयोगनाशकत्वं, नाशकत्वं नाम नाशजनकत्वम् इत्यर्थः। संयोगनाशजनकत्वं पुनः गुणत्वम्, एतदुभयमपि विभागे वर्तते। कुतः विभागे गुणत्वमस्ति? उक्तरीत्या उक्तप्रक्रियया विभागात् पूर्वदेशसंयोगनाशः जायते इति कृत्वा संयोगनाशजनकत्वमपि विभागे विद्यते इत्यतः संयोगनाशकत्वं गुणत्वम् एतदुभयमपि विभागे आगतम् इति लक्षणसमन्वयः। अयञ्च विभागः नवद्रव्येषु विद्यते। अत्र अन्यदपि पूर्वोक्तरीत्या अन्यदपि लक्षणं वक्तुं शक्यते अस्माभिः। यथा संयुक्तव्यवहारहेतुः संयोगः इति उच्यते चेत् विभक्तव्यवहारहेतुः विभागः इत्यपि वक्तुं शक्यते। इमौ संयुक्तौ इति व्यवहारं प्रति असाधारणं कारणं संयोगः इति पूर्वम् उक्तं खलु, तद्वदेव अत्रापि घटपटौ विभक्तौ इति व्यवहारं प्रति असाधारणं कारणं विभागः इति वक्तुं शक्यते। परन्तु अत्र ग्रन्थकारेण संयोगनाशजनकत्वे सति गुणत्वम् इति उक्तं। तत् किमर्थम् इत्युक्तौ शिष्यबुद्धिवैसद्यार्थं। तत् पठामः इदानीं। न्यायबोधिनी पठामः। संयोगनाशकत्वविशिष्टगुणत्वं विभागस्य लक्षणम्। केवलं संयोगनाशजनकत्वं तावदेव उच्यते, गुणत्वम् इति दलं नास्ति इति चेत् अस्माभिः काचित् प्रक्रिया चिन्तिता। प्रथमक्षणे क्रिया, द्वितीयक्षणे विभागः, तृतीयक्षणे पूर्वदेशसंयोगनाशः। तत्र पूर्वदेशसंयोगनाशं यथा विभागः जनयति तथैव क्रियापि पूर्वदेशसंयोगनाशं जनयति इत्यतः संयोगनाशजनकत्वं यथा वा विभागे अस्ति तथा क्रियायामपि अस्ति इत्यतः क्रियायाम् अतिव्याप्तिः। तद्वारणाय किं दलं दत्तं? गुणत्वम् इति दलं दत्तं। केवलं गुणत्वं विभागस्य लक्षणं, गुणः विभागः इति उच्यते चेत् रूपादौ अतिव्याप्तिः। कुतः? रूपमपि गुण एव। अलक्ष्ये रूपादौ लक्षणस्य गुणत्वस्य गमनात् अलक्ष्ये लक्षणसत्वात् अतिव्याप्तिर्भवति। अतः विशेषणदलं संयोगनाशजनकत्वम् इति दलं। संयोगनाशजनकत्वं रूपादौ नास्ति इति कृत्वा न अतिव्याप्तिः। विशेषणमात्र उपादाने क्रियायाः अपि संयोगनाशकत्वात् अतिव्याप्तिवारणाय
गुणत्वमिति विशेष्य उपादानम् इति। इतः परम् परापरव्यवहार असाधारणकारणे परत्वापरत्वे इति अत्र वाक्यमस्ति। अस्माभिः तत्र एवं चिन्तनीयं, लक्षणद्वयपरम् इदं वचनं पृथक् करणीयम्, एकैकमपि लक्षणं। परव्यवहार असाधारणकारणं परत्वम्, अपरव्यवहार असाधारणं कारणम् अपरत्वम् इति अस्माभिः लक्षणद्वयम् इति अस्माभिः चिन्तनीयम्। अत्र एकमेव वाक्यम् अत्र उक्तं, परापरव्यवहार असाधारणकारणे परत्वापरत्वे इति अत्र उक्तं। तथापि अस्माभिः एवं चिन्तनीयमस्ति, परव्यवहार असाधारणं कारणं परत्वम्, अपरव्यवहार असाधारणकारणम् अपरत्वम् इति एवं अत्र लक्षणमस्ति इति चिन्तनीयम्। श्रूयते खलु? सम्यक् श्रूयते। अत्र परव्यवहारः नाम किम् इति चेत् ततः प्राक् किञ्चित् चिन्तनीयमस्ति अस्माभिः। इदं च परत्वं द्विविधं, दिक्कृतं कालकृतम् इति। साक्षात् समीचीनः अर्थः वक्तव्यश्चेत् दिक्कृतं परत्वं नाम दूरत्वम् इत्यर्थः, कालकृतं परत्वं नाम ज्येष्ठत्वम् इत्यर्थः। तदेव वयं स्वीकुर्मः। परव्यवहारः नाम दूरव्यवहारः इति वा स्वीक्रियते अथवा ज्येष्ठव्यवहारः इति वा स्वीक्रियते। रामः लक्ष्मणात् ज्येष्ठः इति व्यवहारः एव परव्यवहारः इति उच्यते। श्रीरामः लक्ष्मणात् ज्येष्ठः इति व्यवहारः एव परव्यवहारः। ज्येष्ठत्वमेव तत्र परत्वं। तथाविधव्यवहारं प्रति असाधारणं कारणं किं? ज्येष्ठत्वं। ज्येष्ठत्व अपरपर्यायं परत्वमेव। तत्र यदि ज्येष्ठत्वमिति कश्चन पदार्थः नास्ति, कथं तैः अयं व्यवहारः भवति लोके? लक्ष्मणात् श्रीरामः ज्येष्ठः, भरतात् लक्ष्मणः ज्येष्ठः इति एवं व्यवहारः न भवति। अतः परव्यवहारं प्रति ज्येष्ठत्वव्यवहारं प्रति असाधारणं कारणं भवति ज्येष्ठत्वरूपं परत्वम् इति एकम्। दिक्कृतं परत्वं नाम दूरत्वम्। इदानीं चेन्नैतः चेङ्गल्पट् अपेक्षया मधुरान्तकं दूरम् इति एवं लोकव्यवहारः अस्ति। चेन्नैतः चेङ्गल्पट् अपेक्षया मधुरान्तकपाठशाला दूरे वर्तते इति परम् इति एवं व्यवहारः वर्तते। अयं व्यवहारः यः दूरत्वव्यवहारः अस्ति, तथाविधव्यवहारं प्रति असाधारणं कारणं भवति दूरत्वं। तदेव अपरत्वं, तदेव परत्वं, क्षम्यतां, तदेव परत्वं। दूरत्वं दिक्कृतं परत्वं। दूरत्वम् इति कश्चन पदार्थ एव नास्ति चेत् चेन्नैतः चेङ्गल्पट् अपेक्षया मधुरान्तकं दूरे वर्तते, मधुरान्तकं परम् इति व्यवहारः एव नोपपद्येत। अतः तथाविधव्यवहारं प्रति असाधारणं कारणम् अस्ति दिक्कृतं परत्वं, तदेव दूरत्वम् इति उच्यते। एवमेव अपरव्यवहारः, तत्रापि अपरत्वं द्विविधं। कनिष्ठत्वम् इति एकम् अपरत्वं, पुनश्च समीपत्वम् इति एकम् अपरत्वं। तत्र कनिष्ठत्वव्यवहारं प्रति नाम श्रीरामात् लक्ष्मणः कनिष्ठः, श्रीरामात् लक्ष्मणः कनिष्ठः इति एवं व्यवहारः विद्यते।
अयं लोकसिद्धः व्यवहारः। एतादृशव्यवहारं प्रति असाधारणं कारणमस्ति कनिष्ठत्वम्। इति कनिष्ठत्वमिति कश्चन पदार्थः नास्ति चेत् कनिष्ठत्वव्यवहारः श्रीरामात् लक्ष्मणः कनिष्ठः इति व्यवहारः नोपपद्येत। अतः तथाविधव्यवहारं प्रति अपरव्यवहारं प्रति कालिकम् अपरत्वं नाम कनिष्ठत्वं, तथाविधव्यवहारं प्रति असाधारणं कारणं भवति अपरत्वम् इति। पुनः चेन्नैतः मधुरान्तकापेक्षया सेङ्गल्पट्टु समीपे अस्ति, सेङ्गल्पट्टु अपरम् इति यः व्यवहारः वर्तते अयमपि लोकसिद्धः व्यवहारः। एतादृशव्यवहारं प्रति असाधारणं कारणमस्ति दिक्कृतम् अपरत्वं। दिक्कृतम् अपरत्वं नाम समीपत्वम्। यदि समीपत्वम् इति कश्चन पदार्थः विद्यते इत्यतः एव एतादृशपदार्थः एतादृशव्यवहारः उपपद्यते, अन्यथा नोपपद्यते इति कृत्वा एतल्लक्षणं प्रणीतं अपरव्यवहार असाधारणकारणे इति द्विवचनं। परत्वञ्च अपरत्वञ्च परत्वापरत्वे, तथा च परव्यवहार असाधारणकारणञ्च अपरव्यवहार असाधारणकारणञ्च परापरव्यवहार असाधारणकारणे इति। इदञ्च इमे च परत्वापरत्वे कुत्र वर्तते, कस्मिन् द्रव्ये वर्तते इति चेत् सर्वेषु मूर्तद्रव्येषु विद्यते। अत एव किन्नाम मूर्तत्वम् इति पृष्टे सति अस्माभिः वक्तुं शक्यते परत्ववत्वं मूर्तत्वम्, अपरत्ववत्वं मूर्तत्वम् इति वक्तुं शक्यते। मूर्तद्रव्याणि कानि? पृथिव्यादि चतुष्टयं मनश्च इति पञ्च मूर्तद्रव्याणि सन्ति। पृथिवी, आपः, तेजः, वायुः, मनः इति इमानि पञ्चद्रव्याणि मूर्तानि। तेषु द्रव्येषु विद्यते परत्वम् अपरत्वं च। तच्च परत्वं द्विविधं, दिक्कृतं कालकृतं। तच्च अपरत्वं द्विविधं, दिक्कृतं कालकृतम् इति। किं नाम दिक्कृतं परत्वं नाम किं? दूरस्थे दिक्कृतं परत्वं। दूरस्थे दूरे विद्यमानवस्तूनि विद्यते किं? दिक्कृतं परत्वं विद्यते। समीपे विद्यमानवस्तूनि विद्यते किं? दिक्कृतम् अपरत्वम् इति। पुनः ज्येष्ठे विद्यते ज्येष्ठत्वं, तत् कालकृतं परत्वं। कनिष्ठे विद्यते अपरत्वं, तत् कालकृतम् अपरत्वं कनिष्ठत्व अपरपर्यायम् इति अस्य तर्कसङ्ग्रहवाक्यस्य अर्थः भवति। इतः परं गुरुत्वम्। आद्यपतनसमवायिकारणं गुरुत्वम्। पृथिवी जलवृत्ति। रूपं रसः गन्धः स्पर्शः संख्या परिमाणं पृथक्त्वं संयोगः विभागः परत्वम् अपरत्वम्। एतदनन्तरं क्रमप्राप्तः गुणः वर्तते गुरुत्वम्। किं नाम गुरुत्वम् इति चेत् आद्यपतन असमवायिकारणत्वं गुरुत्वस्य लक्षणम् इति उच्यते। वृक्षात् फलं पतति, तद् अस्माभिः सर्वैरपि ज्ञायते एव। तत्र फले विद्यमाना या पतनक्रिया, उपरिष्टात् भूमौ फलं पतति, तत्र फले पतनक्रियाः अनन्ताः सन्ति। तत्र वृक्षात् यदि प्रथमं पतनं जायते फले, तत्र प्रथमं पतनं प्रति
असमवायिकारणीभूतः गुणः कः इति चेत् गुरुत्वं। पतति, वृक्षात् फलं पतति। किमर्थं पतति इति पृष्टे गुरुत्ववशात् फलति इत्येव खलु वयं वदामः। तर्हि आद्यपतनं प्रति असमवायिकारणं भवति गुरुत्वम्। तत्र किमर्थम् आद्यत्वम् इति विशेषणं किमर्थं पतने दत्तं? केवलं पतन असमवायिकारणम् इति उच्यताम् इति चेत् तत्र उच्यते, तत्र वृक्षात् फलं पतति खलु, तत्र फले पतनक्रियाः अनन्ताः भवन्ति। तत्र द्वितीयादिपतनक्रिया या वर्तते तादृशपतनं प्रति असमवायिकारणं भवति वेगः, न तु गुरुत्वं। गुरुत्वं निमित्तकारणं भवति। तदा तत्र प्रथमपतने असमवायिकारणं भवति गुरुत्वं। द्वितीयपतनं किं कारणम् इत्युक्तौ वेगः। गुरुत्वमपि कारणं, परन्तु निमित्तकारणं भवति। असमवायिकारणं तावत् प्रथमपतनं प्रत्येव असमवायिकारणं। तथा च आद्यपतनं प्रति असमवायिकारणं। किं नाम असमवायिकारणत्वम् इति चेत् इदानीं संक्षेपेण कथयामि। यत्र समवायसम्बन्धेन कारणं विद्यते तत्र समवायसम्बन्धेन कार्यम् उत्पद्यते चेत् तथाविधकार्यं प्रति तत्कारणम् असमवायिकारणम् इति उच्यते। इदानीं समन्वयं कुर्मः। अत्रैव समवायसम्बन्धेन कारणं गुरुत्वं कुत्र विद्यते? गुरुत्वं नाम गुणः। सः गुणः समवायसम्बन्धेन कुत्र भवति? फले भवति। तत्रैव फले क्रिया जायते, आद्यपतनक्रिया जायते। कार्यं केन सम्बन्धेन इत्युक्तौ समवायसम्बन्धेन जायते। तथा च समवायसम्बन्धेन आद्यपतनत्वावच्छिन्न कार्यता निरूपित। समवायसम्बन्धावच्छिन्ना या कारणता सा एव कारणता असमवायिकारणता इति उच्यते। तथाविधकारणताश्रयत्वमेव आद्यपतन असमवायिकारणत्वम्। तथा च समवायसम्बन्धावच्छिन्न आद्यपतनत्वावच्छिन्न कार्यता निरूपित समवायसम्बन्धावच्छिन्न कारणताश्रयत्वम् आद्यपतन असमवायिकारणत्वम्। तथाविध असमवायिकारणत्वं गुरुत्वे विद्यते इति कृत्वा लक्षणसमन्वयः। तदेव उच्यते द्वितीयपतनक्रियायां वेगस्य असमवायिकारणत्वात् पतनासमवायिकारणं गुरुत्वम् इति उच्यते चेत् वेगे अतिव्याप्तिः तद्वारणार्थम् आद्येति। वेगः तावत् आदौ न उत्पन्नः। तथा च आद्यपतनक्रियां प्रति तत्र असाधारणं गुणः असाधारणम् असमवायिकारणं किञ्चित् गुणः वर्तते। कः गुणः? गुरुत्वमेव। अत एव उक्तम् आद्यपतन असमवायिकारणं गुरुत्वम् इति। उत्तरत्रापि इत्थमेव आद्यस्यन्दन असमवायिकारणं द्रवत्वम् इति लक्षणसन्दर्भेऽपि द्रष्टव्यम् इति कथयति। पश्यामः तत्रापि। आद्यस्यन्दनं, स्यन्दनक्रिया, पतनक्रिया नाम भवद्भिः ज्ञायते। स्यन्दनक्रिया नाम जलादीनां या क्रिया वर्तते सा क्रिया स्यन्दनक्रिया इति उच्यते। तादृशक्रियां प्रति असमवायिकारणीभूतः यः गुणः स एव गुणः किमिति उच्यते? द्रवत्वम् इति उच्यते अस्माभिः। तथा च आद्यस्यन्दनं प्रति असमवायिकारणं द्रवत्वम् इति। अत्रापि अस्माभिः पूर्वोक्तरीत्या असमवायिकारणत्वं नाम किं? यत्र समवायसम्बन्धेन कारणं विद्यते तत्र समवायसम्बन्धेन कार्यम् उत्पद्यते चेत् तथाविधकार्यं प्रति
तथाविधं कारणम् असमवायिकारणम् इति अस्माभिः उच्यते। न श्रूयते। नवीनमहाभागाः हरि ओम् सन्ति वा? यो कनेक्टिविटी इश्यू ममापि न श्रूयते। आम् नवीनः कट्टयिट मरुडि आले कालमे வெளில போயிட்டு மறுபடியும் உள்ள வந்துடுறா. அந்த இது தள்ளேன் பாரு, ஏதோ போன் வந்தது இவனுக்கு. श्रूयते वा? नवीनमहाभागाः श्रूयन्ते, सम्यक् श्रूयते। ओहो, एकनिमेषः श्रूयते? इदानीं श्रूयते, सम्यक् श्रूयते। श्रूयते वा? श्रूयते श्रूयते। इदं च द्रवत्वम् इदं च द्रवत्वं पृथिव्यां जले तेजसि च विद्यते। तदपि द्रवत्वं द्विविधं स्वभावादेव विद्यते चेत् तद्द्रवत्वं सांसिद्धिकं, पूर्वमेव संसिद्धं द्रवत्वं सांसिद्धिकम् इति उच्यते। निमित्तवशात् जातं द्रवत्वं नैमित्तिकं द्रवत्वम् इति उच्यते। सांसिद्धिकं द्रवत्वं जले विद्यते। जले द्रवत्व उत्पादनार्थं किमपि निमित्तं नापेक्ष्यते, अतः तत् जले विद्यमानं द्रवत्वं सांसिद्धिकं द्रवत्वम् इति उच्यते। परन्तु नैमित्तिकं द्रवत्वं, यथा उदाहरणार्थं पृथिव्यां पश्यामः चेत् घृतमस्ति, घनीभूतं घृतमस्ति, तस्य घृतस्य द्रवत्वं सम्पादनीयं चेत् तदर्थम् अस्माभिः निमित्तं किञ्चित् अग्निसंयोगः तत्र सम्पाद्यते। तथा च अग्निसंयोगरूपनिमित्तजन्यं यद्द्रवत्वं तत् घृतादौ जातं द्रवत्वं तत् नैमित्तिकं द्रवत्वम् इति उच्यते। तच्च द्रवत्वं पृथिव्यामपि अस्ति, तेजसि सुवर्णादौ, सुवर्णं किञ्चित् पाषाणवत् अस्ति, तत्र अग्निसंयोगादिनिमित्तात् सुवर्णे जातं यद्द्रवत्वं तद्द्रवत्वं नैमित्तिकं द्रवत्वम् इति उच्यते। तथा च नैमित्तिकं द्रवत्वं पृथिव्यां तेजसि च विद्यते। पृथिव्यां घृतादौ अग्निसंयोगजं द्रवत्वम् उदाहरति। पृथिव्यां कुत्र भोः द्रवत्वम् इत्युक्तौ घृतादौ। तदपि कथम्? अग्निसंयोगादिरूपनिमित्तात् जातं यद्द्रवत्वं
तत् नैमित्तिकं द्रवत्वम् तेजसी सुवर्णादौ इति। अग्रिमं स्नेहः चूर्णादिपिण्डीभावहेतुर्गुणस्नेहः इति अस्ति। स्नेहः इति कश्चन गुणविशेषः। अयं च गुणः जलस्यैव भवति, जलमात्रवृत्तिः अयं गुणः। अयं च स्नेहः किं करोति इति चेत् चूर्णादीनां पिण्डीभावजनने हेतुर्भवति। चूर्णादिकं विद्यते, चपातीचूर्णम् अथवा तण्डुलचूर्णादिकं विद्यते। तत्र किञ्चित् वयं जलं यदि निक्षिपामः तदा चूर्णादीनां परस्परं पिण्डीभावः भवति, परस्परं तत्र चूर्णादिकं स्निग्धं भवति। तथा च चूर्णादीनां पिण्डीभावजनने जलमपि कारणं। कीदृशं जलं? स्निग्धं जलम् अस्ति चेदेव चूर्णादीनां पिण्डीभावः सम्पादयितुं शक्यते। यदि स्नेहः इति गुणः जले नास्ति तर्हि तथाविधेन जलेन चूर्णादीनां पिण्डीभावः नैव भवति। तथा च चूर्णादीनां पिण्डीभावहेतुः गुणः यः वर्तते सः स्नेहः इति उच्यते। चूर्णादिपिण्डीभावहेतुत्वे सति गुणत्वं स्नेहस्य लक्षणम्। पिण्डीभावः नाम किं चेत् चूर्णादेः धारण आकर्षणहेतुभूतः विलक्षणसंयोगः। चूर्णादीनां परस्परं धारणं यथा स्यात्, चूर्णादीनाम् अवयवाः ये सन्ति ते परस्परं धृताः भवन्ति। तथाविध धारण आकर्षण हेतुभूतः यः संयोगः परस्परं तथाविधः संयोगः यथा पुनः विभक्तुमेव न शक्यते, चूर्णादीनां विभाग एव यथा न स्यात् तथाविध संयोगः, सः एव संयोगः विलक्षणसंयोगः एव पिण्डीभावः इति उच्यते। तादृशसंयोगे तथाविधपिण्डीभावे स्नेहः एव असाधारणं कारणं भवति, न तु जलादिगतं यद्द्रवत्वम्। इदानीं प्रश्नः कश्चन वर्तते, द्रवीभूतं यज्जलं तद् चूर्णादौ निक्षिप्यते चेत् परस्परं पिण्डीभावः भवति खलु, चूर्णादीनां पिण्डीभावः भवत्येव। एतदर्थं स्नेहः इति कश्चन गुणः अपेक्षते वा इति चेत् आवश्यकम् इति कथयति। जलादिगतं यद्द्रवत्वं तेन चूर्णादीनां पिण्डीभावः न भवति, अपि तु जले विद्यमानः यः स्नेहः तद्वशादेव चूर्णादीनां पिण्डीभावः भवति। अन्यथा किमर्थं द्रवीभूतं जलं जलगतं यद्द्रवत्वं तदेव भवतु चूर्णादीनां पिण्डीभावहेतुः इति चेत्, यदि भवता तथा उच्यते द्रवत्वं चूर्णादीनां पिण्डीभावं जनयति इत्युक्तौ तर्हि द्रवत्वं सुवर्णेपि अस्ति, सुवर्णेपि द्रवत्वम् अस्ति। तर्हि सुवर्णादिगतं यद्द्रवत्वं तेन इदानीं कुत्र वयं वदामश्चेत् स्पष्टतया वदामः, चूर्णादिकम् अस्ति, द्रुतं सुवर्णं तत्र चूर्णादौ निक्षिप्यते। तथा सति चूर्णादीनां परस्परं पिण्डीभावः स्यात्, परन्तु न जायते। तत्र भवद्भिः द्रवत्वं कारणमित्युक्तं, चूर्णादीनां पिण्डीभावं प्रति हेतुः द्रवत्वं भवतु, स्नेहः मास्तु इति भवद्भिः आक्षेपः कृतः। यदि द्रवत्वं चूर्णादीनां पिण्डीभावे हेतुः स्यात्, चूर्णादौ यदि द्रुतसुवर्णं निक्षिप्यते अथवा सुवर्णादिगतं द्रवत्वं यदि तत्र भवेत् तर्हि चूर्णादीनां पिण्डीभावः स्यात्, परन्तु न जायते तत्र।
अतः अस्माभिः अवगम्यते जले कश्चन असाधारणगुणः अस्ति स्नेहः इति। स एव स्नेहः चूर्णादीनां पिण्डीभावं जनयति इति अस्माभिः अवगम्यते। अतः स्नेह एव असाधारणं कारणं, तत्र चूर्णादिपिण्डीभावं प्रति स्नेह एव असाधारणं कारणम्। अत्र दलप्रयोजनं चिन्त्यते। केवलं गुणत्वम् इति उच्यते चेत् रूपादौ अतिव्याप्तिः, तद्वारणाय चूर्णादिपिण्डीभावहेतुत्वम्। चूर्णादिपिण्डीभावहेतुत्वं तावदेव उच्यतां चेत् किं तत्र कालः साधारणकारणं भवति, कार्यसामान्यं प्रति कालः साधारणकारणं भवति। चूर्णादिपिण्डीभावकार्यं प्रति कालः कारणं भवेत् इति कृत्वा काले अतिव्याप्तिः, तद्वारणाय काले अतिव्याप्तिवारणाय गुणत्वम् इति विशेष्यदलं दत्तम्। विशेषणमात्र उपादाने कालादौ अतिव्याप्तिः, तद्वारणाय विशेष्य उपादानं गुणत्वदल उपादानम्। विशेष्यदलमात्रोक्तौ इतरेषु गुणेषु अतिव्याप्तिः, तद्वारणाय विशेषणदलम् इति एवं चिन्तनीयम्। इदानीं वस्तुतस्तु इति न्यायबोधिनीकाराणां पक्षः कश्चन विद्यते, तदुच्यते द्रुतजलसंयोगः। द्रुतजलसंयोगः एव चूर्णादीनां पिण्डीभावं प्रति हेतुः इति उच्यते। स्नेहः इति कश्चन गुणः स्वीकरणीयः इति नास्ति। द्रुतं जलमस्ति खलु, द्रुतजलसंयोगः चूर्णादीना सह भवति चेत् अलं, तावता चूर्णादीनां पिण्डीभावः जन्यते। पुनः स्नेहः इति कश्चन गुणः किमर्थम् आवश्यकः, तत्कल्पने किमपि प्रमाणं नास्ति इति न्यायबोधिनीकाराः स्वयं स्वमतम् उपस्थापयन्ति। वस्तुतस्तु द्रुतजलसंयोगस्यैव पिण्डीभावहेतुत्वं स्नेहस्य पिण्डीभावहेतुत्वे मानाभावात्। जले इदानीं जलसंयोगः इति तावदेव उच्यतां। किमर्थं द्रुतजलसंयोगः इति उच्यते चेत् जले द्रुतत्वविशेषणात् करकादिव्यावृत्तिः। करकं नाम तत्र किमुच्यते, ऐस् बार् इति उच्यते खलु, हिमः, तदेव करकम् इति उच्यते। तत् जलमेव, परन्तु द्रुतजलं न भवति। इदानीं केवलं जलसंयोगः चूर्णादीनां पिण्डीभावे हेतुः इति उच्यते चेत्, यदा चूर्णादिना सह करकादिसंयोगः भवति तदा पिण्डीभावः नैव भवति। अतः उक्तं द्रुतजलसंयोगः इति। तथा च चूर्णादिपिण्डीभावहेतुर्गुणस्नेहः जलमात्रवृत्तिः इति अयं विषयः अत्र समाप्तः। इतः परं शब्दः श्रोत्रग्राह्यः गुणशब्दः इति। आकाशमात्रवृत्तिः सद्विविधः ध्वन्यात्मकः वर्णात्मकश्च। तत्र ध्वन्यात्मकः भेर्यादौ, वर्णात्मकः संस्कृतभाषादिरूपः। श्रोत्रग्राह्यः श्रोत्रेण ग्राह्यः श्रोत्रग्राह्यः श्रोत्रेन्द्रियजन्यप्रत्यक्षविषयत्वं श्रोत्रग्राह्यत्वं। तथा च श्रोत्रेन्द्रियजन्यप्रत्यक्षविषयत्वे सति गुणत्वं शब्दस्य लक्षणम्। श्रोत्रम् इन्द्रियं नाम यदि अस्माभिः लौकिकभाषायां वक्तव्यं चेत् कर्णः, कर्णेन्द्रियं यदस्ति तद् श्रोत्रम् इन्द्रियं। तज्जन्यं यत् प्रत्यक्षम् अयमकारः, अयं मकारः, अयम् उकारः, अयम् ओङ्कारः इति एवं विधं प्रत्यक्षं शब्दप्रत्यक्षं। तद्विषयत्वे सति गुणत्वं शब्दे वर्तते इति कृत्वा श्रोत्रग्राह्यत्वे सति गुणत्वं शब्दस्य लक्षणम् इति जातम्।
गुणत्वम् इति दलं नास्ति, केवलं श्रोत्रेन्द्रियजन्यप्रत्यक्षविषयत्वं तावदेव अस्ति इति। किं भवति इत्युक्तौ यो गुणः येन इन्द्रियेण गृह्यते तन्निष्ठातिः तदभाव्य नैव इन्द्रियेण गृह्यते इति न्यायः। यो गुणः येन इन्द्रियेण गृह्यते तन्निष्ठा जातिः तदभावश्च तेनैव इन्द्रियेण गृह्यते इति न्यायः। प्रकृते गुणत्वमिति दलं नास्ति चेत् किं भवति? यो गुणः शब्दः येन इन्द्रियेण नाम श्रोत्रेन्द्रियेण गृह्यते तन्निष्ठा जातिः नाम शब्दत्वजातिः तेनैव इन्द्रियेण गृह्यते श्रोत्रेन्द्रियेण गृह्यते इति किम् आगतम् इति चेत् श्रोत्रेन्द्रियजन्यप्रत्यक्षविषयत्वं शब्दत्वेपि अस्ति इति कृत्वा शब्दत्वे अतिव्याप्तिः। तद्वारणाय किमुक्तं? गुणत्वम् इति दलं दत्तं। शब्दत्वं न गुणः परन्तु सामान्यम् इति कृत्वा शब्दत्वे गुणत्वरूपविशेष्य दलाभावात् शब्दत्वे न अतिव्याप्तिः। शब्दत्वे अतिव्याप्ति वारणाय गुण इति, रूपादौ अतिव्याप्ति वारणाय श्रोत्र इति। इदानीं श्रोत्रग्राह्यत्वम् इति अस्ति। तत्र एवं चिन्तयामः, श्रोत्र इति पदं त्यजतु, केवलं ग्राह्यत्वं प्रत्यक्षविषयत्वम् इत्येतावदेव अस्ति दलं। यत् प्रत्यक्षविषयत्वं रूपादौ अपि अस्ति। कुतः? चक्षुरिन्द्रियजन्यप्रत्यक्षत्वं, चक्षुरिन्द्रियजन्यप्रत्यक्षविषयत्वं ग्राह्यत्वं रूपादौ अपि अस्ति इति कृत्वा अतिव्याप्तिः। तद्वारणाय श्रोत्रेन्द्रिय इति अंशः तत्र योजनीयः। रूपादौ अतिव्याप्तिवारणाय श्रोत्रेति। अयञ्च शब्दः त्रिविधः विद्यते। अत्र मूलपाठे उक्तं ध्वन्यात्मकः वर्णात्मकः इति। तत्र ध्वन्यात्मको वा भवतु वर्णात्मको वा भवतु सः त्रिविधः। कः? संयोगजः, विभागजः, शब्दजः इति। तत्र एकैकस्य उदाहरणं पश्यामः। संयोगजः शब्दः, भेरी इति कश्चन वाद्यविशेषः विद्यते। तेन वाद्यविशेषेण सह दण्डस्य संयोगे सति अभिघाते सति निष्पद्यते शब्दः। तथा च भेरीदण्डसंयोगजन्यः यः शब्दः वर्तते सः संयोगजः शब्दः इति उच्यते। द्वितीयः शब्दः, अत्रैव उदाहरणद्वयं। भेरीदण्डसंयोगजः भाङ्कारादिशब्दः, पुनः हस्त अभिघातसंयोगजन्यः मृदङ्गादिशब्दः। मृदङ्गेन सह हस्तस्य संयोगे सति यथा शब्दः उत्पद्येत तथाविधसंयोगः यदि भवति तेन संयोगेन निष्पद्यमानः यः शब्दः सः शब्दः संयोगजः शब्दः इति उच्यते। वंशे पाट्यमाने, वंशः नाम तमिळ्भाषायां मूङ्गिल्वृक्षः इति। तस्य उत्पाटने सति, पाट्यमाने सति, विभजने सति, दलद्वय विभागे सति जायते चटचट इति शब्दः। सः शब्दः विभागजन्यः शब्दः इति उच्यते। तृतीयः शब्दः वर्तते शब्दजः शब्दः। दूरे शब्दः जायते, श्रोत्रदेशं प्रति सः शब्दः कथं श्रूयते, तत्र श्रोत्रदेशे सः शब्दः कथं श्रूयते इति चेत् दूरे भेर्यावच्छिन्न आकाशे उत्पन्नः शब्दः
शब्दान्तरम् उत्पादयति, सः पुनः शब्दान्तरम् उत्पादयति, सः पुनः शब्दान्तरम् उत्पादयति। एवं क्रमेण श्रोत्रावच्छिन्न आकाशे, श्रोत्रदेशे अथवा कर्णसस्कुल्यवच्छिन्न नभसि आकाशे यः शब्दः उत्पद्यते स एव शब्दः श्रूयमाणः विद्यते। सः शब्दः शब्दजः शब्दः इति उच्यते। शब्दोत्पत्तिदेशमारभ्य श्रोत्रदेशपर्यन्तं वीचीतरङ्गन्यायेन, अत्र वीचीतरङ्गन्यायः कदम्बमुकुलन्यायः इति न्यायद्वयमस्ति। अत्र एकः शब्दः दशदिक्अवच्छिन्नः यः शब्दः वर्तते तथाविधं शब्दं प्रथमशब्दः उत्पादयति चेत् सः वीचीतरङ्गन्यायः इति उच्यते। कदम्बमुकुलन्यायः इत्युक्तौ एकः शब्दः शब्दान् दशदिक्षु दशशब्दान् उत्पादयति चेत् तत् सः न्यायः कदम्बमुकुलन्यायः इति मुक्तावल्यां कारिकायाम् उक्तमस्ति। तत्र अयं विषयः द्रष्टव्यः। तथा च वीचीतरङ्गन्यायः कदम्बमुकुलन्यायेन वा निमित्तपवनेन तत्र पवनः वायुः अपि कारणं निमित्तकारणं। दूरे उत्पन्नः शब्दः भवद्भिः श्रूयते चेत् तदनुगुणः वायुः अपि अपेक्षते अस्माकं। यदि वायुः तदनुगुणः वायुः नास्ति चेत् भवद्भिः दूरे उत्पन्नः शब्दः श्रोतुं न शक्यते। तथा च वीचीतरङ्गन्यायेन कदम्बमुकुलन्यायेन वा शब्दजन्यः यः शब्दः सः श्रूयते कथम् इत्युक्तौ वायुसहकारिणा इति। शब्दधाराः जायन्ते, ते एव शब्दधाराः भवद्भिः श्रूयन्ते इति कृत्वा श्रूयमाणः यः शब्दः सः शब्दजन्यः शब्दः। तथा च संयोगजन्यः, विभागजन्यः, शब्दजन्यः शब्दः इति त्रिविधः शब्दः वर्तते। तत्र उत्तरोत्तरशब्दं प्रति पूर्वपूर्वशब्दः कारणं भवति। समवायसम्बन्धेन शब्दं प्रति समवायसम्बन्धेन शब्दः कारणं, यद् निमित्तकारणं भवति। तथा च तत्र उत्तरोत्तरशब्दे पूर्वपूर्वशब्दः कारणं निमित्तकारणं भवति। इतः परं बुद्धिलक्षणं सर्वं व्यवहार हेतुः गुणः बुद्धिर्ज्ञानम् इति। ज्ञानं बुद्धिः सर्वमपि पर्यायशब्दः। किमर्थं बुद्धिर्ज्ञानम् इति उक्तम् इति चेत् नैयायिकैः बुद्धिर्नाम गुणः इति उच्यते। सांख्यैः अथवा वेदान्तिभिः बुद्धिर्नाम द्रव्यम्, अन्तःकरणं, महत्तत्त्वम् इति एवं किञ्चित् तत्त्वं तैः उच्यते। तद् निरासार्थमेव अस्माभिः उच्यते। भवद्भिः सर्वलोकसिद्धः यः व्यवहारः ज्ञानम् इति यद् उच्यते तदेव ज्ञानम् अस्माभिः बुद्धिः इति उच्यते इति दृढतया प्रदर्शनार्थमेव बुद्धिर्ज्ञानम् इति उक्तम्। बुद्धेः लक्षणमस्ति सर्वव्यवहारहेतुः। यत् कोऽपि वा व्यवहारः भवतु, घटव्यवहारः, पटव्यवहारः, तन्तुव्यवहारः, कपालव्यवहारः, यत् कोऽपि व्यवहारः भवतु, अर्थं बुद्ध्वा शब्दरचना इति न्यायः अस्ति। अर्थज्ञानं भवति चेदेव वक्तुः वक्त्रा शब्दप्रयोगः कर्तुं शक्यते। तर्हि किम् आवश्यकं? शब्दप्रयोगं प्रति अर्थज्ञानम् आवश्यकं। तर्हि ज्ञानं व्यवहारं प्रति शब्दप्रयोगं प्रति कारणं भवति। तदेव सर्वोऽपि व्यवहारः, सर्वस्य व्यवहारः इति न, सर्वश्च असौ व्यवहारश्च सर्वव्यवहारः, सर्वोऽपि व्यवहारः। तादृशव्यवहारं प्रति असाधारणं कारणं गुणः भवति बुद्धिः, ज्ञानम् इति।
व्यवहारः शब्दप्रयोगः ज्ञानं विना शब्दप्रयोगः नैव भवति इति कृत्वा शब्दप्रयोगरूपः यः व्यवहारः तादृशव्यवहारहेतुत्वं ज्ञानस्य विद्यते इति कृत्वा ज्ञानस्य लक्षणम् उपपन्नम्। इयं बुद्धिः द्विविधा, सा द्विविधा स्मृतिः अनुभवश्च इति। तत्र प्रथमं स्मृतिविषये उच्यते। संस्कारमात्रजन्यं ज्ञानं स्मृतिः स्मृतिं लक्षयति। तत्र एका प्रक्रिया इतः पूर्वं किञ्चित् द्रष्टव्या वर्तते। अस्माकम् अद्य घटानुभवः जायते, घटं पश्यामः, घटानुभवः जायते। कालान्तरे अस्माकं किमपि घटतुल्यं किञ्चित् पदार्थं पश्यामः, तदा अत्र दृष्टस्य घटस्य अस्माकं स्मरणं भवति। तर्हि अनुभवः आदौ अपेक्षते, कालान्तरे स्मरणं जन्यते। कथम् इदानीं जातः यः अनुभवः कालान्तरे कथं स्मरणम् उत्पादयति चेत् अनुभवः तावत् इदानीम् उत्पद्यते, नश्यति च। कालान्तरे कथं स्मरणम् उत्पादयति अथवा उत्पद्यते इति चिन्ता करणीया अस्माभिः। तद् उपपत्त्यर्थम् अस्माभिः मध्ये एकं सेतुः, ब्रिड्ज् इव किञ्चित् व्यापारः अङ्गीकर्तव्यः। कः व्यापारः इत्युक्तौ संस्कारः इति नाम तस्य। भावना, भावनाख्यः संस्कारः इति उच्यते। तर्हि इदानीम् अनुभवः नश्यति। अनुभवः किं भवति? घटानुभवः जायते। घटानुभवः संस्कारं जनयित्वा सः अनुभवः नश्यति। कालान्तरे किमपि उद्बोधकं किञ्चित् अस्ति चेत् सः संस्कारः उद्बुद्धः भवति। उद्बुद्धेन संस्कारेण घटविषयकं स्मरणं जन्यते इति काचित् प्रक्रिया। तर्हि स्मरणं कथं जायते इत्युक्तौ संस्कारादेव जायते। श्रूयते खलु? भोः श्रूयते खलु भवताम्? श्रूयते श्रूयते आचार्यः, सम्यक् श्रूयते। अस्तु। तथा च स्मरणं संस्कारात् जायते इति वक्तव्यम्। अनुभवः आदौ, अनुभवः उत्पन्नः, संस्कारः जनितः अनुभवेन, अनुभवः नष्टः। अयं च संस्कारः तिष्ठति। उद्बोधकवशात् संस्कारः यदा उद्बुद्धो भवति तदा उद्बुद्धात् संस्कारात् स्मरणं जायते इति एवं काचित् प्रक्रिया विद्यते। इदानीं स्मरणं संस्कारात् जायते, तथा च संस्कारजन्यं ज्ञानं स्मृतिः इति वक्तुं शक्यते। मात्रपदम् अस्ति। किमर्थं? को अर्थः तस्य इति चेत् पूर्वं भवद्भिः पठितं स्यात्। चक्षुर्मात्रग्राह्यो गुणो रूपम् इति सन्दर्भे भवद्भिः पठितं स्यात्। स एव अर्थः अस्माभिः अत्रापि चिन्तनीयः। संस्कारमात्रजन्यं ज्ञानं स्मृतिः इत्यस्य कः अर्थः इति चेत् संस्कारजन्यं अथ च संस्कार इतर अजन्यं यज्ञानं भवति तदेव ज्ञानं स्मृतिः इत्यर्थः। तथा च संस्कारजन्यत्वे सति संस्कार इतर अजन्यत्वे सति ज्ञानत्वं स्मृतेः लक्षणम् इति फलितम्। इदानीं कुत्रचित् एकस्यां स्मृतौ समन्वयं कृत्वा पश्यामः। इदानीम् अद्य पाठः श्रूयते, अनुभवः सञ्जातः। कालान्तरे स्मृतिविषये अन्यः कोऽपि पाठयति चेत् तदा भवतां संस्कारः उद्बुद्धो भवति। ओ अयमेव विषयः मया पूर्वं श्रुतः इति भवतां स्मरणम् आगच्छति।
तर्हि तत् स्मरणं कथं भवति? संस्कारात् जायते, भावनाख्यसंस्कारः इति भवति, तस्मात् जायते। तथा च संस्कारजन्यत्वविशिष्टज्ञानत्वं स्मृतेः लक्षणम्। अत्र पदम् एकं लुप्तमस्ति, संस्कारमात्रजन्यत्वविशिष्टज्ञानत्वं स्मृतेः लक्षणम् इति पङ्क्तिः भवेत्। मम पुस्तके संस्कारजन्यत्वम् इति अस्ति, सः अशुद्धपाठः। संस्कारमात्रजन्यत्वविशिष्टज्ञानत्वं स्मृतेः लक्षणम् इति। तत्र विशेषणदलं नास्ति, केवलं ज्ञानत्वं स्मृतेः लक्षणम् इति उच्यते चेत् तदा ज्ञानं द्विविधम् इत्युक्तम्। एकं स्मरणं, स्मृतिः, अन्यः तावत् अनुभवः इत्युक्तम्। ज्ञानत्वं स्मृतौ अपि अस्ति, अनुभवेपि अस्ति। तर्हि यदि ज्ञानत्वं स्मृतेः लक्षणम् इति कथयामः तर्हि अनुभवे अतिव्याप्तिः, तद्वारणाय विशेषणदलं। विशेषणदलं नाम संस्कारमात्रजन्यत्वम् इति। अनुभवः अस्माभिः वक्ष्यते, चतुर्विधः अनुभवः। प्रत्यक्षम्, अनुमितिः, उपमितिः, शाब्दबोधः। यः कोऽपि अनुभवः संस्कारजन्यः नास्ति। प्रत्यक्षम् इन्द्रियजन्यः अनुभवः, अनुमितिः अनुमानजन्यः अनुभवः, उपमितिः उपमानजन्यः अनुभवः, शाब्दबोधः शब्दजन्यः अनुभवः। यः कोऽपि अनुभवः संस्कारजन्यः न भवति इति कृत्वा संस्कारमात्रजन्यत्वम् अनुभवे नास्ति इति न अतिव्याप्तिः। इदानीं संस्कारमात्रजन्यत्वं तावदेव अस्तु, ज्ञानत्वम् इति दलं मास्तु इति चेत् तत्र उच्यते संस्कारध्वंसे अतिव्याप्तिः। संस्कारध्वंसे अतिव्याप्तिः। ध्वंसं प्रति प्रतियोगी कारणं। घटः इति प्रतियोगी अस्ति चेदेव घटप्रतियोगिकः ध्वंसः घटध्वंसः जायते। घटध्वंसं प्रति घटः कारणं, पटध्वंसं प्रति पटः कारणं। तर्हि संस्कारध्वंसं प्रति किं कारणं? संस्कारः कारणं। तर्हि संस्कारमात्रजन्यत्वं संस्कारध्वंसे वर्तते इति तत्र अतिव्याप्तिः। तद्वारणार्थं किम् आवश्यकं? ज्ञानत्वम् इति दलं। ध्वंसे तावत् अभावत्वमेव वर्तते, ज्ञानत्वं न वर्तते इति कृत्वा न अतिव्याप्तिः। संस्कारध्वंसे अतिव्याप्तिवारणाय विशेष्य उपादानम् ध्वंसं प्रति प्रतियोगिनः कारणत्वात् संस्कारध्वंसेऽपि संस्कारजन्यत्वस्य सत्वात् इति। अस्तु, इदानीं मात्रपदं किमर्थं? संस्कारजन्यत्वे सति ज्ञानत्वं तावदेव उच्यताम्। संस्कार इतर अजन्यत्वार्थक मात्रशब्दः किमर्थम् इति प्रश्नः। संस्कारजन्यत्वे सति ज्ञानत्वम् इति उच्यते चेत् प्रत्यभिज्ञा इति किञ्चित् अनुभवः अस्ति, तत्र अतिव्याप्तिः। प्रत्यभिज्ञा नाम किम् इति आदौ अस्माभिः ज्ञातव्यम्। सोऽयं देवदत्तः इति अनुभवः, सः अयं देवदत्तः। अयं देवदत्तः इति अंशः तावत् सन्निकृष्टः। एतद्देशे एतत्कालवृत्तिपदार्थः किम्? अयम् इति अंशः। अयम् इति कदा वदामः वयं? सन्निकृष्टे वर्तमानकालीने सति तत्रैव अयम् इति व्यपदेशः सङ्गच्छते। असन्निकृष्टे कोऽपि अथवा इदानीं नास्त्येव, तदा अयम् इति व्यपदेशः अस्माभिः न क्रियते। तर्हि अयं सोऽयम् इत्यत्र अंशद्वयमस्ति। अयम् इति एकः अंशः, सः इति एकः अंशः। तत्र अयम् इति अंशे किम्? अनुभवः विद्यते। ज्ञानत्वं किं? सोऽयम् इति ज्ञाने ज्ञानत्वमपि विद्यते,
संस्कारजन्यत्वमपि विद्यते। कथम् इति चेत् तत्र अयमंशः अस्ति, पुनः तत्तांशः अस्ति। तत्र तत्तांशः यः अस्ति तदंशे प्रयोजकः वर्तते संस्कारः। अयम् इति अंशे प्रयोजकः अस्ति इन्द्रियसन्निकर्षः। तर्हि संस्कार इन्द्रियसन्निकर्ष एतत् उभयजन्यं ज्ञानमस्ति। सोऽयम् इति ज्ञानं तद् प्रत्यभिज्ञा इति उच्यते। अनुभवः अयम्। अस्मिन् अनुभवे संस्कारजन्यत्वमपि अस्ति, ज्ञानत्वमपि अस्ति इति कृत्वा सोऽयं देवदत्तः इति ज्ञाने प्रत्यभिज्ञायाम् अतिव्याप्तिर्भवति। तद्वारणार्थं मात्रपदम् उपयुक्तम्। इदानीं पश्यन्तु, सोऽयम् इति प्रत्यभिज्ञायां किं संस्कारमात्रेण जन्यते वा इयं प्रत्यभिज्ञा? नास्ति खलु। संस्कार इतरः इन्द्रियसन्निकर्षः तद्वशात् अयम् इत्यंशे प्रत्यक्षं जन्यते। तथा च एतज्ज्ञानं संस्कारमात्रजन्यं न भवति, संस्कार इतर इन्द्रियसन्निकर्षजन्यं भवति इति कृत्वा संस्कार इतर अजन्यत्वरूपं संस्कारमात्रजन्यत्वम् अत्र अस्मिन् प्रत्यभिज्ञात्मकज्ञाने नास्ति इति कृत्वा न अतिव्याप्तिः। प्रत्यभिज्ञायाम् अतिव्याप्तिवारणाय मात्रपदम् इतः परम् अत्र स्मृतिलक्षणं समाप्तम्। इदानीम् अनुभवः, स्मृतिभिन्नं ज्ञानम् अनुभवः, तद्भिन्नं ज्ञानम् अनुभवः। ज्ञानं द्विविधमेव उक्तम्। एका स्मृतिः, द्वितीयम् अनुभवः इति। तत्र स्मृतेः लक्षणम् उक्तमेव। तर्हि स्मृतिभिन्नम् अपरं यज्ञानमस्ति तदेव अनुभवः इति उच्यते। तर्हि स्मृतिभिन्नत्वे सति ज्ञानत्वम् अनुभवस्य लक्षणम्। सः अनुभवः द्विविधः। एकः यथार्थः, अपरः अयथार्थः इति। यथार्थानुभवः, अयथार्थानुभवः इति द्विविधः अनुभवः विद्यते। तद्भिन्नत्वं नाम स्मृतिभिन्नत्वं। तद्भिन्नं ज्ञानम् अनुभवः इति अस्ति। तत् नाम किं तत् इति चेत् पूर्वप्रक्रान्तं स्मृतिः, तत् स्मृतिभिन्नत्वमेव अत्र विवक्ष्यते। तथा च स्मृतिभिन्नत्वविशिष्टज्ञानत्वम् अनुभवस्य लक्षणम् इति जातम्। तत्र विशेषणदलं नास्ति, स्मृतिभिन्नत्वम् इति अंशः नास्ति, केवलम् अनुभवत्वं तावदेव उच्यते। एवं खलु। विशेषण अनुपादाने स्मृतिभिन्नत्वे सति अनुभवत्वं नास्ति, स्मृतिभिन्नत्वे सति ज्ञानत्वम् अनुभवस्य लक्षणं। तत्र विशेष्यदलं ज्ञानत्वं, विशेषणदलं स्मृतिभिन्नत्वं। केवलम् इदानीं विशेष्यदलमेव उच्यते चेत्, ज्ञानत्वदलमेव उच्यते चेत्, ज्ञानत्वम् अनुभवे यथा वर्तते तथा स्मृतौ अपि अस्ति इति कृत्वा तत्र अतिव्याप्तिः। तद्वारणार्थं किं दलं दत्तं? स्मृतिभिन्नत्वम् इति दलं दत्तं। स्मृतिभिन्नत्वं स्मृतौ न भवति इति कृत्वा न अतिव्याप्तिः। तथा च विशेषण अनुपादाने स्मृतौ अतिव्याप्तिः। तद्वारणाय विशेषणदलं। विशेष्यदलं ज्ञानत्व अनुपादाने केवलं स्मृतिभिन्नत्वं तावदेव उच्यते चेत् घटादौ अतिव्याप्तिः। कुतः? घटोऽपि स्मृतिभिन्न एव, पटोऽपि स्मृतिभिन्न एव। तथा च स्मृतिभिन्नत्वम् अनुभवस्य लक्षणम् इति उच्यते चेत् अलक्ष्ये घटपटादौ अपि स्मृतिभिन्नत्वम् अस्ति इत्यतः तत्र अतिव्याप्तिः। तद्वारणाय अनुभवत्वं। घटपटादौ अनुभवत्वं नास्ति इति कृत्वा न अतिव्याप्तिः इति। स्मृतिभिन्नत्वे सति ज्ञानत्वम् एतद् दलद्वयमपि आवश्यकम् इति अत्र उक्तम्।
अत यथार्थानुभवः अयथार्थानुभवः इति द्विविधः अस्ति। तत्र यथार्थानुभवविषये चिन्तयामः। तद्वति तत्प्रकारकः अनुभवः यथार्थः सैव प्रमा इत्युच्यते। अत्र अन्यस्मिन् ग्रन्थे यथा रजते इदं रजतम् इति ज्ञानम्। अत्र किञ्चित् सावधानं श्रोतव्यम्। तच्छब्देन प्रकारीभूतः धर्मः स्वीकर्तव्यः। इदानीं रजते इदं रजतम् इति ज्ञानमिदस्ति, तत् सत्यज्ञानं प्रमात्मकज्ञानम् इति उच्यते। रजते इदं रजतं, रज्जौ इयं रज्जुः इति ज्ञानं यदस्ति तत् सत्यज्ञानं परमात्मकज्ञानम् इति उच्यते। ज्ञानमित्युक्तौ अवश्यं विशेष्यं प्रकारः संसर्गः इति अंशत्रयं तु अवश्यं भवत्येव। तर्हि शुक्तौ इदं रजतम् इति यत् ज्ञानं जातं तत्र विशेष्य अंशः अस्ति पुरोवर्तिपदार्थः रजतपदार्थः। प्रकारः वर्तते रजतत्वं। तर्हि रजतत्वमेव अत्र प्रकारः भवति। तज्ज्ञानीयप्रकारः एव तच्छब्देन स्वीकर्तव्यः। तर्हि तत् नाम रजतत्वं, तद्वान् नाम रजतत्ववान् रजतपदार्थः, तद्वती रजतत्ववती पुरोवर्तिनी रजते रजतत्वप्रकारकः यः अनुभवः भवतां जायते, पुरोवर्तिनी रजते रजतम् इदं रजतम् इति अनुभवः यः जायते स एव अनुभवः अस्माभिः प्रमा यथार्थानुभवः सत्यज्ञानम् इति एवम् उच्यते। ततो नाम ज्ञाने यः यस्मिन् ज्ञाने भवद्भिः समन्वयः कर्तव्यः तज्ज्ञानीयप्रकारः एव तच्छब्देन स्वीकर्तव्यः। रजते इदं रजतम् इति प्रमात्मकज्ञाने प्रमालक्षणस्य समन्वयः करणीयश्चेत् रजते इदं रजतम् इति ज्ञाने प्रकारीभूतः यो धर्मः रजतत्वं तत् तत्पदेन स्वीकर्तव्यं। तद्वान् रजतत्ववान् पुरोवर्तिपदार्थः रजतं, तद्वती रजते रजतत्वप्रकारकः यो अनुभवः रजतत्वं प्रकारः यस्य अनुभवस्य सः अनुभवः रजतत्वप्रकारः अथवा रजतत्वप्रकारकः अनुभवः इति उच्यते। तद्वती तत्प्रकारकः अनुभवः यथार्थानुभवः सैव प्रमा इत्युच्यते। तद्वती इति सप्तमी विभक्तिः श्रूयते। तद्वान् तद्वन्तौ तद्वन्तः इत्यत्र तद्वती तद्वतोः तद्वत्सु इति सप्तमी विभक्तिः। तत्र सप्तमी विभक्ति एकवचनं तद्वती इति अस्ति। तत्र सप्तम्यर्थः कः इति चेत् विशेष्यत्वम् इति अर्थः। तर्हि कः अर्थः आगतः? सप्तम्यर्थः विशेष्यत्वं, प्रकृत्यर्थः तद्वान्। उभयोः केन सम्बन्धेन अन्वयः? आधेयता सम्बन्धेन अन्वयः। तर्हि तद्वन्निष्ठा विशेष्यता इति अर्थः, अथवा सप्तम्यर्थः विशेष्यताकत्वं। तर्हि एकदेशे विशेष्यतायां तद्वत् तद्वतः आधेयता सम्बन्धेन अन्वयः, तथा च तद्वन्निष्ठविशेष्यताकत्वम् इति तद्वती इति अंशेन लब्धः अर्थः। तर्हि तद्वती तद्वती इत्युक्तौ तद्वन्निष्ठविशेष्यताकत्वम् इति अर्थः।
पुनः तत्प्रकारकत्वम् इत्यत्र तत्शब्देन प्रकारीभूतः धर्मः ग्राह्यः श्रूयते खलु भोः? श्रूयते श्रूयते महाभागाः। तथा च तद्वद् विशेष्यकत्वे सति तत्प्रकारकत्वे सति अनुभवत्वं यथार्थानुभवस्य लक्षणम्। तद्वति इत्यस्य तद्वद् विशेष्यकत्वम् अथवा तद्वन्निष्ठविशेष्यताकत्वम् इति वा अर्थः। तत्प्रकारकत्वं नाम तन्निष्ठप्रकारताकत्वम् अथवा तत्प्रकारकत्वं वा अर्थः। अनुभवत्वम् इति दलत्रयम्। तद्वद् विशेष्यकत्वे सति तत्प्रकारकत्वे सति अनुभवत्वम्। समन्वयः क्रियते। रजते इदं रजतमिति ज्ञानम्। तत्र तत्शब्देन प्रकारीभूतः धर्मः रजतत्वं गृह्यते। रजतत्ववतु रजतं तद्विशेष्यकत्वमस्ति। रजते इदं रजतमिति ज्ञानमस्ति खलु, तत्र प्रकारः रजतत्वं। विशेष्यं किं भवति? पूर्ववर्तिपदार्थः। किं तत्? रजतमेव। तच्च रजतं रजतत्ववदेव। तथा च रजतत्ववत् रजतं विशेष्यं यस्मिन् ज्ञाने तज्ज्ञानं रजतत्ववत् विशेष्यकम् इति उच्यते। तथा च तस्मिन् ज्ञाने रजतत्ववद् विशेष्यकत्वमस्ति। पुनः रजतत्वप्रकारकत्वमपि अस्ति, पुनः ज्ञानत्वमपि अस्ति इति कृत्वा किं दलत्रयमपि आगतम् इति कृत्वा रजते इदं रजतमिति ज्ञानं यथार्थज्ञानम् इति जातम्। अस्य निष्कर्षः क्रियते। रजतत्ववन्निष्ठविशेष्यतानिरूपित रजतत्वनिष्ठप्रकारताशाली ज्ञानत्वं यथार्थानुभवस्य लक्षणम्। तद्वन्निष्ठविशेष्यतानिरूपित तन्निष्ठप्रकारताशालित्वं शालित्वे सति ज्ञानत्वं यथार्थानुभवस्य लक्षणम् इति निष्कर्षः क्रियते। अस्य निष्कर्षस्य प्रयोजनं श्वः चिन्त्यते अस्माभिः। अत्रैव उपसंहरामि। भोः अत्रैव अद्य समापयामः। धन्यवादाः। इदानीं संयोजकवर्यान् मुकुन्दाचार्यान् सम्प्रार्थ्य धन्यवादसमर्पणाय। नमस्ते। एतावत्कालपर्यन्तम् एकादशदिवसीयकार्यशालायां प्रथमदिने स्वीयवचसा अस्मान् अनुग्रहं कृतवद्भ्यः श्री डॉक्टर नवीन महाभागेभ्यः हार्दिकान् धन्यवादान् व्याहरामि। एवं अन्येषां छात्राणाम् अन्येषाम् अध्यापकानां श्रोतॄणां च अनेकान् धन्यवादान् व्याहृत्य विरमामि। श्वः मध्याह्ने 2:30 पुनर्मिलामः। धन्यवादाः। प्रश्नाः सन्ति चेत् वाट्सप् मध्ये पृच्छन्तु कृपया।